स्क्रीन् दृश्यते खलु? आम्। ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। नमो नमः। मम नाम अनघा। अद्य अहं काश्यपीयकृषिपद्धतेः विषये लघुशास्त्रीयं विषयं प्रस्तुतम् इच्छामि। अयं ग्रन्थः प्राचीनभारतस्य कृषिशास्त्रस्य एकः अत्यन्तं महत्त्वपूर्णः ग्रन्थः अस्ति, किन्तु अल्पप्रचलितः। अस्मिन् प्रकल्पे अहं काश्यपीयकृषिपद्धतौ कृषकलक्षणौ, भूमिकर्षणं, धान्यसङ्ग्रहणं च एकं शास्त्रीयम् अध्ययनम् इति विषयः स्वीकृतवती। भारते वदन्ति शरीरमाद्यं खलु धर्मसाधनम् इति। धर्मसाधनार्थम् आद्यं साधनं शरीरमेव। शरीरस्य आद्यं कर्तव्यं धर्मसाधनमेव। अतः शरीरं तथा संरक्षणीयं येन धर्मसंरक्षणं समीचीनतया कर्तुं शक्यते। कदा शरीरस्य संरक्षणं पोषणं भवति इत्युक्तौ यदा शरीरपोषणयोग्य आहारः भुज्यते, अथवा शुद्धः सत्त्वपूर्णः आहारः भुज्यते, तदा एव इदं भवितुम् अर्हति। अतः आहारः शुद्धः सत्त्वपूर्णश्च स्यात्। यदा तद् भवति तर्हि तस्य प्राप्त्यर्थं या कृषिः क्रियते सापि तादृशी एव भवेत्। कृषेः इतिहासः अपि अत्यन्तं प्राचीन एव वर्तते। 9,000 वर्षेभ्यः प्रागेव कृषिरासीत् इति क्वचित् उल्लेखः अपि अस्ति। एतत् शास्त्रं रूपेण अपि आसीत् इति अनेकान् उल्लेखान् वयं द्रष्टुं शक्नुमः। तेषु अन्यतमः काश्यपीयकृषिपद्धतिः इति। कश्यपमुनिः प्राचीनभारतस्य एकः प्रसिद्धः कृषिशास्त्रविद् आसीत्। तेन विरचित काश्यपीयकृषिपद्धतिः अस्माकं कृते अत्यन्तं मूल्यवानः ग्रन्थः अस्ति। अस्मिन् ग्रन्थे कश्यपः केवलं परम्परानुसारं न आसीत्, मतं मम इति पदप्रयोगेन सः स्वयं स्वविचारान् प्रकटयति। अस्मिन् विषये अधिकृत्य अग्रिमे पश्यामः। अस्मिन् ग्रन्थेऽस्मिन् 4 भागाः उपलभ्यन्ते। प्रथमः भागः धान्यादिकृषिक्रमकथनं, द्वितीयः भागः शाकादिकृषिक्रमकथनं, तृतीयश्च भोज्यक्रमकथनम्, अन्तिमः भागः निवेदनक्रमकथनम् इति। एवं 4 भागाः अस्मिन् ग्रन्थे सन्ति। ग्रन्थेऽस्मिन् कृष्यर्थम् अपेक्षिताः अनेके विषयाः चर्चिताः निरूपिताः सन्ति। तत्र मृदः संरक्षणं, चयनं कथं कर्तव्यम् इति सर्वमपि अत्र विवृतरूपेण लभते। अत्र सस्यानां कृते कीदृशा रोगाः, तस्य परिहारः कः, इतोपि अनेके विचाराः अत्र ग्रन्थे चर्चिताः भवन्ति। यतोपि अनेके विचाराः सन्ति, तथापि एषः ग्रन्थः प्रसिद्धं न प्राप्तः। अतः तस्य परिचयार्थं तत् पाठनं कर्तव्यम् इति धिया इयं प्रस्तुतिः अत्र क्रियते। भारतीयशास्त्रपद्धत्यां यः कोऽपि ग्रन्थो वा भवतु, अथवा कश्चन ग्रन्थभागः, कश्चन विषयः अधीयते इत्युक्तौ तत्र अनुबन्धचतुष्टयम् इति व्यवस्था भवति। 4 अनुबन्धाः के ते इत्युक्तौ श्लोकः एवमस्ति: विषयश्चाधिकारी च ग्रन्थस्य च प्रयोजनं सम्बन्धश्च चतुर्थोऽस्ति इत्यनुबन्धचतुष्टयम् इति।
अधिकारी विषयः सम्बन्धः प्रयोजनम् इति एते अंशाः ग्रन्थस्य आदौ उच्यन्ते। अत्र अपि काश्यपीयकृषिपद्धतिः इति ग्रन्थस्य अनुबन्धचतुष्टयं वर्तते एव। सम्पूर्णः ग्रन्थः पाठ्यतः विषयः न इत्यतः अत्र यः विषयः तस्य कथम् चतुष्टयं योजनम् इति अत्र पश्यामः। प्रथमः विद्यते विषयः। काश्यपीयकृषिपद्धतौ कृषिकलक्षणं, भूमिकर्षणं, धान्यसङ्ग्रहणं च। अत्रस्य प्रयोजनम् अस्य शास्त्रीय अध्ययनस्य प्रयोजनं काश्यपीयकृषिपद्धतौ वर्णितानां त्रयाणां विषयाणां कृषकलक्षणस्य, भूमिकर्षणस्य, धान्यसङ्ग्रहणस्य च शास्त्रीयं परिचयं दातुमस्ति, येन श्रोतारः प्राचीनभारतीयकृषिशास्त्रस्य विधीनां सामान्यं दर्शनं लभते। अधिकारी संस्कृतस्य भारतीयज्ञानपरम्परायाश्च विद्यार्थिनः, ये जनाः कृषेः धर्मसम्बन्धं जिज्ञासन्ते ते सर्वे अपि अधिकारिणः। अत्र सम्बन्धः बोध्यबोधकभावसम्बन्धः। ग्रन्थचयनस्य कारणम् अयं ग्रन्थः अल्पप्रचलितः अपि च अत्यन्तं महत्त्वपूर्णः अस्ति। अस्मिन् ग्रन्थे कृषिः, यज्ञः, धर्मः, लोककल्याणं च एतेषां सम्यक् समन्वयं दृश्यते। कृषिशास्त्रं केवलं व्यावहारिकं शास्त्रं नास्ति, तत् धर्मस्य, दर्शनस्य, आचारस्य च अङ्गमस्ति इति अयं ग्रन्थः प्रतिपादयति। अतः अयं ग्रन्थः अध्ययनाय विशेषतः योग्यः। यथा प्रस्तुतेः अनुबन्धचतुष्टयं दृष्टं, तथा अस्य ग्रन्थस्य अपि अनुबन्धचतुष्टयं विद्यते। सर्वेषु ग्रन्थेषु वयम् आधिक्येन पश्यामः ग्रन्थे एव मङ्गलश्लोक अथवा ततः उत्तरेषु श्लोकेषु वा वयम् अनुबन्धचतुष्टयं साक्षात् वा अथवा आराध्वा द्रष्टुं शक्नुमः। परन्तु अस्मिन् ग्रन्थे विशेषतः तत् न उपलभ्यते। तथापि ग्रन्थस्य श्लोकान् दृष्ट्वा अत्र अनुबन्धचतुष्टयस्य निर्णयः कर्तव्यः भवति। अत्र श्लोकाः क्षम्यताम्। धर्मवित् क्षत्रियो राजा प्रजारक्षाधुरन्धरः दण्डयित्वात् दण्ड्यांस्तु सत्यं धर्मं च सर्वतः स्थापयित्वा विशेषेण वर्णाश्रमरतानपि प्रजाः सुप्तकृतिः काले पोषयेत् देवतुष्टये। अत्र विषयः राजधर्मः, प्रजाधर्मश्च कृषिशास्त्रं धर्माश्रितं सर्वेषां जीवनाधारः। धर्मम् आधारीकृत्य कृषिः इति अत्र विषयः भवितुम् अर्हति। राज्ञः धर्मः भवन्ति, प्रजानां धर्माः भवन्ति, वर्णाश्रमिणां च धर्माः भवन्ति। कृषिविषये तैः अनुसर्तव्याः धर्माः के इति प्रधानः अत्र विषयः भवितुम् अर्हति। पुनश्च धर्मस्य अङ्गभूतः कृषिः कथं कर्तव्यः, तत्र अपेक्षिताः अन्ये तत् सम्बन्धाः अंशाः सर्वे अपि अत्र विषयः भवितुम् अर्हति। प्रयोजनं सत्यस्थापनं, धर्मरक्षणं, देवतुष्टिः, प्रजापोषणं, लोककल्याणं, सफला सृष्टिः। कृषिविषये तैः अनुसर्तव्याः धर्माः के इति प्रधानः अत्र विषयः अस्ति। प्रयोजनमत्र देवतुष्टिद्वारा धर्मसंरक्षणमिति वक्तुं शक्नुमः। देवतुष्ट्यर्थं यज्ञयागाः कर्तव्यः। तदर्थम् अपेक्षितानि यानि अङ्गानि अथवा औषधिवनस्पतयः सन्ति, तेषां वर्धनं यदि समीचीनं कृषिपद्धत्या क्रियते तर्हि तत् अङ्गीकृत्य ये यागाः अनुष्ठीयन्ते तैः यागैः देवताः तुष्टाः भवन्ति। तुष्टाः देवताः सकलजीवराशेः कल्याणार्थम् अपेक्षितान्
आध्यात्मिक आदिभौतिक आदिदैविकान् अंशान् प्रयच्छन्ति इत्यतः लोककल्याणमपि अनेन सिद्धं भवति। अधिकारी राजशासकः गृहस्थाश्च वर्णाश्रमानुसारिणः कृषिकर्मरताः सर्वे अपि। अधिकारित्वं नाम फलस्वामिनः। अत्रोक्तस्य प्रयोजनस्य धर्मरक्षणस्य लोककल्याणस्य च एते अपि फलस्वामिनः इत्यतः सर्वे वर्णाश्रमिणः अत्र अधिकारिणः भवन्ति इति उक्तम्। सम्बन्धः बोध्यबोधकभावसम्बन्धः इति अत्र निरूप्यते। अनन्तरं भूतयज्ञः कृषिशास्त्रस्य आधारः इति अत्र कश्यपमुनिः उक्तवान्। द्वितीयो भूतयज्ञस्तु तन्निदानं मतं मम तस्मात् सर्वेषु देशेषु भूमिशो रक्षणावृत्ति। भूतयज्ञः कृषिशास्त्रस्य आधारः। पञ्चमहायज्ञेषु द्वितीयः भूतयज्ञः। के ते पञ्चमहायज्ञाः इत्युक्तौ देवयज्ञः, भूतयज्ञः, पितृयज्ञः, मनुष्ययज्ञः, ब्रह्मयज्ञः। अत्र भूतयज्ञः अस्य शास्त्रस्य मूलाधारः इति सः प्रतिपादयति। कृषिकर्म केवलं भूमिकर्षणं नास्ति, तत् सर्वप्राणिनां सेवारूपः यज्ञः। भूतयज्ञः कृषिकर्म भूतयज्ञस्वरूपं। देवयज्ञस्य अनन्तरं भूतयज्ञः प्रधानः। अत्र यदा कृषकः अन्नम् उत्पादयति तदा सः भूतयज्ञं करोति। भूतयज्ञः अर्थात् वनस्पतिसेवा कृषिकर्मणा, पशुपालनं च भूतयज्ञः, सर्वप्राणिनां पोषणं यज्ञः। अत्र कश्यपमुनिः मतं मम इति स्पष्टतया उक्तवान्। अर्थात् न केवलं कृषिवृत्तिः परन्तु सर्वेषामपि कर्तुं शक्नोति इति। कृषिकर्मः पवित्रकर्मः। एतेन कारणेन काश्यपीयकृषिपद्धतिः साधारणकृषिग्रन्थेभ्यः भिन्ना। सा कृषिं धर्मेण योजयति। अग्रे अग्रिमः श्लोकः। तदर्हद्रव्यमाद्यं तु सस्यादिः परिकीर्तितः सस्योदयफला भूमिः धृता वाराहरूपिणा। अयं श्लोकः सप्तमश्लोकस्य दार्शनिकं क्रमम् अग्रे नयति। भूतयज्ञाय शुद्धद्रव्यम् आवश्यकम्। तत् द्रव्यं कुतः आगच्छति? वनस्पतितः, सस्यतः च। वनस्पतयः कुतः जायन्ते? अर्थात् भूमितः। अतः विष्णुना वाराहरूपेण धृता भूमिः एव सर्वयज्ञस्य मूलाधारः इति उक्तमस्ति। कृषकः विना यज्ञः असम्भवः। कृषि एव यज्ञस्य प्रारम्भः इति अत्र उक्तम्। देवयज्ञः शुद्धद्रव्यमिच्छति। अत्र शुद्धद्रव्यम् इत्युक्तौ सस्यादिः। भूमिः सस्यस्य आकारः, अतः कृषिः एव यज्ञस्य आधारः इति वयं ज्ञास्यामः। सस्यादिः यज्ञद्रव्यम् इति उच्यते। वनस्पतयः सर्वोत्तमाः द्रव्याणि। शुद्धत्वं भूमिसम्पर्कात् आगच्छति। कृषिं विना यज्ञः असम्पूर्णः। अत्र श्लोके भूमिः वाराहरूपेण धृता इत्यपि उक्तम्। अर्थात् विष्णुः भूमिम् उद्धृतवान्।
भूमिसेवा विष्णुसेवा समा। अतः कृषकः भगवत्कार्यं करोति इति वयं वदामः। अत्र भूमिः, सस्यं, यज्ञः, देवतुष्टिः एषः क्रमः कृषिशास्त्रस्य आत्मा इति अत्र प्रतिपादितमस्ति। अग्रे ततः सृष्टिस्तु सफला तेन मोदति सृष्टिकृत् अतः सस्यं धराप्राणः धराय वृत्तिरुत्तमा। अयं श्लोकः अस्य प्रस्तावनायाः सर्वात्मिककाव्यात्मकः। कश्यपः वदति सस्यं धराप्राणः, सस्यमेव भूमेः प्राणशक्तिः। यथा प्राणं विना मनुष्यः मृतः तथा सस्यं विना भूमिः निष्प्राणा। सः अपि वदति सृष्टिकृत् मोदते। यदा सृष्टिः सफला भवति तदा ब्रह्म अपि आनन्दति। कृषिकर्म सम्यक् जायते चेत् समस्त सृष्टिः आनन्दति। अयं विचारः तैत्तिरीयोपनिषदि अपि अन्नं ब्रह्म इत्यनेन सम्बन्धः अस्ति। अत्र सस्यं धराप्राणः वृत्तिरुत्तमा सृष्टिकृत् इति चत्वारः पदाः मूल्यमिति। सस्यम् अर्थात् धान्यं वनस्पतिश्च भूम्याः फलं। धराप्राणः अर्थात् भूमेः जीवनशक्तिः सस्यमेव। वृत्तिरुत्तमा भूमेः सर्वोत्कृष्टकृत्यं। सृष्टिकृत् ब्रह्म सृष्टेः कर्ता। अत्र सफलसृष्टिः किम्? यदा सर्वे जनाः स्वकर्मयत्नेन कुर्वन्ति तदा धर्मपालनेन सृष्टिः पूर्णा भवति। कृषिः अपि स्वधर्मपालनमेव। यः कृषकः श्रद्धया भूमिं कर्षति सः स्वधर्मं पालयन् सृष्टेः समृद्धिं वर्धयति इति। अत्र पञ्चकोशः सम्बन्धः अपि वर्तते। पञ्चकोशेषु अन्नमयकोशः प्रथमः। शरीरस्य मनसः बुद्धेश्च आधारः अन्नमेव। अन्नमयं हि सौम्यं मनः इति छान्दोग्य उपनिषद् वदति। अनेन मनः निर्मितमिति। अतः अन्नं ब्रह्म इति तैत्तिरीयोपनिषदः वचनम्। अन्नं केवलं भोजनं नास्ति, तत् ब्रह्मस्वरूपमेव इति। अनन्तरं सस्यस्य अधिकृत्य अपि अत्र श्लोकः वर्तते। माङ्गल्यसूत्रं च तथा सस्यमाहुर्दिवौकसः सस्यादिरेव मोदिन्याः जीवनाडी कलात्मिका। अयं श्लोकः प्रस्तावनायाः भक्त्यात्मकः उत्कर्षः। दिवौकसाः अर्थात् देवाः सस्यं प्रशंसन्ति। ते वदन्ति यत् सस्यं भूदेव्याः माङ्गल्यसूत्रम् अस्ति। यथा माङ्गल्यसूत्रं विना स्त्री अमङ्गला, तथैव सस्यहीना भूमिः अपि अमङ्गला इति। माङ्गल्यसूत्रं सर्वाधिकं पवित्रं मङ्गलचिह्नं। सस्यपूर्णभूमिः मङ्गला, सस्यहीना भूमिः अमङ्गला। वनस्पतयः मोदिन्याः जीवनाडिः सन्ति, तासां विना भूमिः निष्प्राणा। अतः कृषिः केवलं कर्म नास्ति, सा भूदेव्याः पूजा एव। अत्र माङ्गल्यसूत्रम् अर्थात् विवाहितया रक्षासूत्रं, सस्यं भूदेव्याः रक्षासूत्रं। माङ्गल्यसूत्रं मङ्गलं प्रददाति, पतिसम्बन्धस्य चिह्नं। सस्यं जीवनं प्रददाति, भूमि प्राणिसम्बन्धस्य चिह्नम्। अत्र दिवौकसाः किं वदन्ति इत्युक्तौ सस्यं दिव्यप्राणिनामपि पूज्यं, वनस्पतिसेवा देवसेवा, कृषिः देवैः प्रशंस्यते। जीवनाडी इति शब्दस्य अर्थः कलात्मिका इति। नाडी प्राणस्य प्रवाहमार्गः, सस्यं भूमेः प्राणनाडी,
कला सृजनशक्तिः इति। अत्र कश्यपमुनिः अस्मिन् श्लोके प्रस्तावनां समाप्यत। यः कृषकः भूमिं रक्षति सः जगतः माङ्गल्यं रक्षति इति अत्र प्रतिपादितमस्ति। अधुना वयं काश्यपीयकृषिपद्धतेः विषयं प्रारम्भं कुर्मः। अस्य विषयस्य नाम कृषकलक्षणानि कृषेश्च महत्त्वम्। अस्मिन् भागे कश्यपमुनिः एकं मौलिकं प्रश्नः पृच्छति। कः कृषकः? कृषिः किमर्थम्? कृषिकर्म केवलं भूमिकर्षणं किम्? उत तस्मात् अधिकं किमपि? एतेषां प्रश्नानाम् उत्तराणि अत्र अन्विष्यामहे। कश्यपः न केवलं विधिना वर्णयति, सः कृषेः दार्शनिकं, धार्मिकं, सामाजिकं च स्वरूपं प्रकाशयति। कृषिः कीदृशी भवेत्? कीदृशी कृषिः समृद्धिं जनयति इति कृषिः कश्यपः वदति। सर्वेषामेव तेषां तु कृषिवृत्ति सनातनी, शुभदा भूतिदा श्लाघ्या, यथा न्याया प्रवर्तनात्। सनातनधर्मे कृषिः जीवनस्य प्रमुखः अङ्गः मन्यते। सा प्राचीनकाले जनानां कृते सुखेन जीवनयापनाय मुख्यव्यवसायः आसीत्। सा शुभदा तथा भूतिदा इति कथ्यते, येन च समाजस्य पालनपोषण समर्थनयोः महत्त्वपूर्णभूमिकां निर्वहन्ति। सर्वेषामेव तेषां तु इत्यस्ति। तत्र तेषाम् इत्यनेन प्रजाः, जनाः, ते ग्राह्याः इति। तेषां जनानां सर्वेषां कृषिवृत्ति सनातनी आसीत्। सनातनी इत्युक्तौ पुरातनी, बहुकालात् पूर्वात् आरभ्य सा जनेषु आसीत् इत्यर्थः। सा च शुभदा भूतिदा श्लाघ्या च भवति। कदा भवति इत्युक्तौ यदा न्यायप्रवर्तनात् भवति। यथा विधिः अस्ति, यथा नियमाः सन्ति, यथा श्रुतिः स्मृतिः वा बोधयति, तथा कृषिकार्यं करणात् सः कृषिवृत्तिः शुभदा, शान्तिदा, भूतिदा भवति, मङ्गला प्रयच्छति। कृषिवृत्तिः न्यायोक्तप्रकारेण यदा आचर्यते तदा समृद्धिं जनयति इति अस्मिन् श्लोके ग्रन्थकारः बोधयति। अत्र ज्ञायते यथा न्यायप्रवर्तनात् धार्मिकरूपेण धर्मानुसारेण यदा कृषिवृत्तिः आचर्यते तदा शुभदा भूतिदा भवति, मङ्गलं ददाति, समृद्धिं प्रयच्छति। अत्र धर्मस्य कृषिवृत्तस्य समन्वयं द्रष्टुं शक्नुमः। अत्र एकः चर्चाप्रश्नः भवति। भवतः अनुसारं सनातनीवृत्तिः किमर्थमुच्यते इति अत्र अहम् एकः प्रश्नः अत्र स्थापितवती। अग्रे गच्छामः। अग्रिमः श्लोकः। ब्राह्मणाः, क्षत्रियाः, वैश्याः स्वकर्मनिरता अपि कृषिकर्मसु योग्यास्ते साधुश्लाघ्यं हि तद्विदुः। प्राचीनभारतीयसमाजे चत्वारो वर्णाः आसन्। ब्राह्मणाः, ये अध्यापन, हवन, पूजादिषु प्रवृत्ताः आसन्। क्षत्रियाः, ये सैन्यसेवायां, राज्यरक्षणे, राज्ञः सेवायां च निरताः आसन्। वैश्याः, ये वाणिज्यव्यापारयोः संलग्नाः आसन्। शूद्राः, ये कृषौ, पशुपालने, अन्येषु सेवकार्येषु च प्रवृत्ताः आसन्। सर्वे अपि कृषौ अनियन्त्रितरूपेण भागं ग्रहीतुं प्रोत्साहिताः आसन्।
यद्यपि धर्मे प्रत्येकवर्णस्य विशिष्टकर्तव्यं निर्दिष्टमासीत्, तथापि कृषिशास्त्रे कृषिः सार्वत्रिकव्यवसायत्वेन निर्दिष्टा। अग्रे यज्ञानामपि चादारः प्राणिनां जीवदायकं कृषिकर्म प्रशंसन्ति मुनयो दिव्यचक्षुषः। यज्ञानामपि चादारः प्राणिनां जीवदायकम्, अर्थात् कृषिः यज्ञानाम् आधारः तथा सर्वप्राणिनां जीवनदायिनी च अस्ति। दिव्यचक्षुषः मुनयः एतत् जानन्ति, अतः ते कृषिकर्म प्रशंसन्ति। अत्र त्रयः स्तम्भाः सन्ति: यज्ञाधारः, जीवदायक, दिव्यचक्षुः। यज्ञाधारः अर्थात् अन्नं विना कोऽपि यज्ञः असम्पूर्णः। कृषिः यज्ञस्य मूलाधारः इति अर्थम्। जीवदायक, कृषि केवलं मनुष्याणां न, सर्वेषां प्राणिनां पोषक। तैत्तिरीय उपनिषद् वदति, अन्नात् परजन्यः अन्नेन जीवन्ति। दिव्यचक्षुः अर्थात् दिव्यदृष्टिसम्पन्नाः मुनयः कृषेः विश्वव्यापकमहत्त्वं पश्यन्ति। तेषां दृष्ट्या कृषिकर्म आध्यात्मिकसाधना इति। प्राचीनभारतीयचिन्तने कृषिः न केवलं मानवजीवनस्य पोषणार्थम् अपितु यज्ञानां, पशूनां, सर्वेषां जीवितानां च आधाररूपेण कल्पिता आसीत्। तस्याः अत्यावश्यकभूमिकां ज्ञात्वा वैदिककाले ऋषयः मुनयश्च कृषेः उचितस्थानं दत्तवन्तः। तस्याः सम्मानार्थं स्तोत्राणि अपि रचितवन्तः। तेषु अन्नसूक्तमिति प्रसिद्धं स्तोत्रं विशेषतया उल्लेखनीयम् अस्ति, यत्र अन्नम् इत्यस्य जीवनदायक दैवीय स्वभावं स्तौति। सूक्तमिदं वैदिकपरम्परायां प्रतिष्ठितं, यत्र अन्नस्य पोषणस्य दैवत्वस्य च मध्ये पवित्रसम्बन्धः प्रकाश्यते। तथा च कृषेः जीवनपोषणे आध्यात्मिकसाधनायां च महत्त्वं गाम्भीर्येण स्वीक्रियते। अत्र अन्नसूक्तस्य एकः पङ्क्तिः: ॐ अन्नपते अन्नस्य नो देहि, नित्योद्धाराय तव नः स्म तन्निधेहि, भूयिष्ठां ते नम उक्तिं विधेम, शतं हिमां शरतं जीवेम। वैदिकपरम्परायाम् अन्नपति इति पदम् अन्नस्य प्रभुः इत्यर्थः, यः दैवीपोषणस्य समृद्धेश्च प्रतीकः अस्ति। एषः देवः प्रजापतिना अथवा अन्नपूर्णया सह सामान्यतया अभिज्ञायते। सर्वजीवनस्य च पोषणशक्तेः प्रतिनिधिं करोति। वेदेषु अन्नप्रार्थना केवलं शारीरिकपोषणार्थं न भवति, अपि तु आध्यात्मिकपोषणस्यापि याचनं बोधयति। अत्र अन्नम् इति शब्दः ऋतेन सह सम्बन्धः अपि अस्ति। अग्रे देवानां च मुनीनां च ते मताः प्रीतिदायिनः, धनानामपि सर्वेषां कृषिरेव परं धनम् इति। अत्र
प्राचीनचिन्तधारायां ये कृषिभूमेः पालनपोषणेन निरताः आसन् ते मन्यन्ते यत् उपदेवताः ऋषयश्च तान् प्रति अनुग्रहं ददाति इति। यतो हि कृषिः जगतः अतीव मूल्यवान् उपक्रम इति आदृतः आसीत्। कृषिः न केवलं जीवननिर्वाहनस्य साधनम्, अपि तु वास्तविकसमृद्धेः स्वरूपमिति मन्यते स्म, या सर्वान् अन्यान् ऐश्वर्यरूपान् अतिशेते। सा मानवदैवयोः मध्ये गाढसम्बन्धं सूचयति, भूमिं प्रति आधारभावं जनयति, या आध्यात्मिका भौतिकसमृद्धयोः मूलाधारः अस्ति। काश्यपीयकृषिपद्धत्यानुसारं धनानां क्रम एवम् अस्ति। कृषिः सर्वोत्तमः परमं धनमिति, ततः गोपालनम्, ततः वाणिज्यम्, अन्ते च हिरण्यम्। अर्थात् यतः कृषिः प्रतिवर्षं नवं धनं ददाति, जीवनं पोषयति, देवान् च तोषयति, अतः सा सर्वधनानाम् उत्तमा इति उच्यते। परतन्त्र्यहरं चैव नित्यं लक्ष्मीविलासकृतं तथा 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 इति क्षम्यताम्, तथातीतीनां दैवानां स्वकुटुम्बस्य जीवतम्। अस्मिन् श्लोके कश्यपः कृषेः त्रीन् महान् लाभान् वर्णयति। प्रथमः, पारतन्त्र्यहरम्। कृषिः मनुष्यं स्वतन्त्रं करोति। कृषकः अन्यस्य आश्रयं विना, अन्यस्य आज्ञां विना स्वयं स्वजीवनं निर्वहन्ति। एषः स्वातन्त्र्यस्य भावः अन्यत्र दुर्लभः। द्वितीयः, नित्यं लक्ष्मीविलासकृतम्। कृषिः प्रतिदिनं नवां समृद्धिम् आनयति। लक्ष्मीः केवलं धनं नास्ति, सा सुखं, शान्तिः, पूर्णता च। कृषकस्य गृहे प्रतिदिनं लक्ष्म्याः विलासः, निवसस्यं, नवः फलं, नवजीवनम्। तृतीयः, अतिथीनां देवानां स्वकुटुम्बस्य च जीवधनम्। कृषिः केवलं कृषकस्य परिवाराय नास्ति, सा अतिथीन् पोषयति, देवयज्ञान् सम्पादयति, समाजस्य च जीवनाधारः भवति। अतः कृषकः एकः गृहस्थः, तस्य धर्मः सर्वेषां पोषणम्। अस्यां चित्रकथनायां कृषकस्य सम्पूर्णदिनचर्यं दर्शिता। प्रातःकाले सूर्योदयः उत्थाय वृषभैः भूमिं कृष्ट्वा सस्यं रक्षित्वा, सायङ्काले देवपूजां कृत्वा, अतिथीन् स्वीकृत्य सत्कार्यं कृत्वा धान्यसमृद्धिं प्राप्य एवं कृषकः स्वधर्मं पालयति। एषः एव श्लोके वर्णितः भावः। कृषिः परतन्त्र्यहरा, लक्ष्मीविलासकरी, जीवनपोषणी च इति। अधुना वयं काश्यपीयकृषिपद्धतेः द्वितीयं विषयं प्रारम्भं कुर्मः। भूमिकर्षणम् इति। भूमिकर्षणं, व्रीहिकर्षणश्च। प्रथमे विषये वयं कृषेः दार्शनिकं, धार्मिकं च स्वरूपम् अधीतवन्तः। कृषिः किमर्थमिति। अधुना तस्मात् अग्रे गच्छामः। कृषिः कथं करणीयम् इति। अस्मिन् विषये कश्यपः अत्यन्तं व्यावहारिकः अस्ति। सः वदति, भूमिं कथं कर्षयेत्, बीजानि कथं वपेत्,
रोपणं कथं कुर्यात् एतत् सर्वं वैज्ञानिकदृष्ट्या यत्नपूर्वकं परम्परानुसारं च करणीयमिति सः प्रतिपादितमस्ति। अत्र श्लोकाः बीजावापस्तु विविधो निर्दिष्टः शास्त्रकोविदैः क्वचित् शालेय भूम्यां तु कर्षणं वृषभैः शुभैः अतो निर्दिष्टमेतेषां बीजानां व्रीहिसन्ततेः कन्दादीनामपि तथा वर्धनं प्रथमं स्थले। अस्य अध्यायस्य अन्तर्गतानां बीजानां रोपणाय भूमेः प्रस्तुतीकरणं विवृतमस्ति। बीजरोपणात् पूर्वं भूमेः कर्षणसम्बन्धेः विभिन्नाः नियमाः विशेषज्ञैः निर्दिष्टाः सन्ति। विशेषतः उदाहरणत्वेन धान्यस्य भूमिः प्रस्तुतीकरणस्य विवरणं प्रदर्शितमस्ति। कर्षणकर्मणि योज्यमानाः वृषभाः पूर्वमेव सम्यक् प्रशिक्षिताः भवितुम् अर्हन्ति। अत्र व्रीहिबीजानि प्रथमं समीपवर्तिषु प्रदेशेषु वपन्ति। तत्र तानि अङ्कुरितानि भवन्ति। यावत्पर्यन्तं ते अङ्कुराः पर्याप्तदीर्घाः न भवन्ति तावत्पर्यन्तं तान् वर्धयन्ति। तदनन्तरम् एते अङ्कुराः कृषिकर्मणः परवर्तिषु प्रक्रियासु उपयुज्यन्ते। आधुनिककृषिव्यवहारेषु अपि एताः प्रक्रियाः सूक्ष्मतया परीक्षिताः सन्ति, यत्र वैज्ञानिक अनुसाधनं तासां परिष्करणे सहायकं जातम्। व्रीह्य अङ्कुराणि निर्माणं स्वास्थ्ययुक्तानां तरुणवनस्पतीनां विकासाय क्रमबद्धानां चरणाय पद्धतिभ्याम् अनुष्ठ्यन्ते। क्षम्यताम्, जलाशयकृषिकरणम् अथवा शुष्ककृषिकरणमिति अस्याः प्रक्रियाः क्रमबद्धाः निर्देशः अधः अत्र अस्ति। अयं विषयः अधिकृत्य एकः चलनचित्रमस्ति, तदहं दृश्यामि। Paddy seeds are first sown in nearby areas. There they sprout and grow until the saplings become sufficiently tall. After that, these saplings are used in the subsequent stages of agricultural work. Even in modern agricultural practices, these processes have been examined in great detail, where scientific research has contributed to their refinement. The production of paddy seedlings is a collection of systematic steps for the development of healthy young plants, which are later used for transplanting in the main field. This process is generally carried out by two methods: the wet nursery method, Jalashaya Krisikaranam, or the dry nursery method, Shuska Krisikaranam. Among these, the wet nursery method is the more widely practiced traditional process in many paddy cultivation areas. अत्र पञ्च चरणाः सन्ति इति काश्यपीय कृषिपद्धतेः उक्तमस्ति। उत्तमबीजानां चयनम्, अल्पवनम् अङ्कुरणं च,
स्थलचयनं तथा तयारी, कर्षणं मर्दनं च, भूमिसम्पोषणम्। समयः नास्ति इति कारणात् अहम् अग्रे गच्छामि। Pat अग्रे अस्ति क्षेत्रप्रकारः तथा भूमिकर्षणम्। अत्र श्लोकाः। कार्यमित्येवमादिष्टं कृषिकर्मविचक्षणैः जलाक्षेत्रे च तद्भिन्नैः तलसिक्ते शुभस्यले। भूकर्षणं च वृषभैः कारयित्वा यथाक्रमं बीजावापनयोग्यानि क्षेत्राणि विविधानि तु। जलमिश्रितेषु क्षेत्रेषु तथा अन्येषु प्रदेशेषु यत्र जलं नास्ति उभयत्रापि भूमिः वृषभैः कर्षणीया। एषा कर्षणप्रक्रिया चयनितां भूमिं सम्यक् सज्जीकरोति, या व्रीहि कृषये अत्यन्तम् उपयुक्ता भवति तथा कृषिकर्मणि प्रवृत्तये सज्जा भवति। अत्र जलक्षेत्रम् अस्ति चेत् नद्याः समीपे नीचभूमिः, वर्षाकाले जलपूर्णः मृत्तिका मृदुला। शुष्कक्षेत्रम् उन्नतभूमिः, कठिनमृत्तिका वर्षधारितम्। मिश्रक्षेत्रम् अस्ति चेत् मध्यभूमिः इत्युच्यते, पाषाणः तृणानि च मौसमानुसारम् आर्द्रता। उद्यानक्षेत्रम् वृक्षाणां लतानां कदलीनां च कृते योग्याः भूमिः। अत्र वृषभैः किमर्थं योज्यते इत्युक्तौ जलक्षेत्रे वृषभपादैः मृत्तिका मृदुला समतला च रोपणाय उत्तमा भवति। शुष्कक्षेत्रे गाढकर्षणेन कठिनभूमिः भिद्यते, जलधारणशक्तिः वर्धते। अग्रे कारयित्वा समीकृत्य चाडाङ्कुरन्यासनं तु वा कल्पयेयुर्यथाशक्ति युक्त्या च स्थलयोग्यकम्। भूमेः प्रकारानुसारं सिद्धायां भूमौ रोप्याङ्कुराः रोपणीयाः। अन्येषु प्रदेशेषु व्रीहिबीजानि आदौ अङ्कुरितानि कृत्वा रोप्याङ्कुररूपेण संवर्धयन्ते। यदा ते सिद्धाः भवन्ति तदा एते रोप्याङ्कुराः सिद्धायां भूमौ पुनः रोप्यन्ते, येन सम्यग् वृद्धेः उत्तमाः परिस्थितयः सुनिश्चिताः भवन्ति। अत्र अङ्कुरन्यसनं कथम् अस्ति इत्युक्तौ साक्षात् स्थापनं केवलं यान्त्रिकं कार्यं नास्ति। न्यसनम् इत्यनेन सावधानेन श्रद्धया यत्नेन च स्थापनम्। प्रत्येकं कृषिकार्यं धार्मिकं भारं वहति। अत्र समीकृत्य भूमिं समतलां कुरु इति प्रथमः भागः। कर्षणानन्तरं भूमिः समतलीकरणीया। विषमभूमिः क्वचित् जलामग्नः क्वचित् शुष्काः, समतलभूमिः समानजलवितरणं सुनिश्चितयति। स्थलयोग्यकं क्षेत्रे प्रकारः निश्चयनु। भूमेः प्रकारः, मृत्तिका, आर्द्रता, जलनिकासः, एतत् सर्वं पठित्वा उचितं पद्धतिं चिनुत। अनन्तरं
अंकुरन्यसनं रोपणं यान्त्रिकं नासीत् न्यसनम् इत्यनेन पूज्यभावः समानान्तरेषु स्थाप्यन्ते प्रायः सस्यस्य मङ्गलाय प्रार्थनासहिताः अनन्तरं युक्त्या कौशलेन तर्केण यत्नेन च रोपणानन्तरं जलप्रबन्धः तत्कालम् आरभ्यते कृषकः प्रत्येकं चरणे चिन्तयति निरीक्षते अनुकूलयति च अत्र मार्गद्वयं भवन्ति प्रथमः मार्गः साक्षात् रोपणं भूमिः सज्जा चेत् अंकुरः साक्षात् रोप्यन्ते द्वितीयमार्गः अंकुरः वृष्याशयः रोपणं बीजानि प्रथमं वर्धयित्वा पश्चात् मुख्यक्षेत्रे रोपयन्ते जीवनधरः वर्धते अनन्तरं लतादिस्थापने चैवं वृक्षाणां स्थापने तथा कदलीकन्दविन्यासे ह्यङ्कुरस्थापने अपि च भूकर्षणादिकं सर्वं कृषिकार्यं तु युक्तः परम्परोपदेशात् च कार्यत् फलसिद्धये लताकृषौ वृक्षारोपणे कदलीरोपणे तथा रोप्याङ्कुराणां रोपणे कर्षणम् अत्यन्तं महत्त्वपूर्णमस्ति कृषौ भूमेः सम्यक् प्रस्तुतीकरणम् अत्यन्तावश्यकं भवति तथा तत् कुशलतया करणीयमिति यदा एतत् सम्यक् विधिना क्रियते तदा कृषिः फलप्रदा भवति अपेक्षितफलानि च सम्पादयति क्षम्यताम् अत्र आङ्ग्लभाषायाम् अहम् एकः प्रश्नः स्थापितवती The verse says results come only through parampara upadesha. In the age of AI, is parampara still relevant? केवलं परम्परा उपदेशेन एव फला आगच्छन्ति इति अत्र श्लोकः वदति परन्तु अस्मिन् AI काले परम्परा आवश्यकम् अस्ति वा अथवा यदा परम्परा गच्छति चेत् किं भवति इति अत्र एक चर्चा प्रश्नः अस्ति अहम् अग्रे गच्छामि अधुना वयं काश्यपीय कृषिपद्धतेः तृतीयं विषयं प्रारम्भं कुर्मः खादप्रयोगः सस्यरक्षणं धान्यसङ्ग्रहणं च प्रथमे विषये वयं कृषेः दर्शनम् अधीतवन्तः द्वितीये विषये भूमिकर्षणस्य बीजवापनस्य च विज्ञानम् अधीतवन्तः अधुना कृषिचक्रस्य अन्तिमः भागः सस्यस्य रक्षणं कटनं मर्दनं तथा धान्यसङ्ग्रहणम् इति पश्यामः कश्यपः अस्मिन् विषये वदति यत् कृषकस्य परम् एषः एव अस्य विषयस्य केन्द्रीयः सन्देशः इति अत्र श्लोकः अजाशकृतकरणैरेवं गवां चापि शकृत्कणैः लतावृत्तातिभिर्वापि प्राप्यसारे सयत्रके अस्मिन् श्लोके कश्यपः खादप्रयोगस्य विषये वदति अजाशकृत् गोशकृत् लतावृत्तयः च एते त्रयः प्रकाराः प्राकृतिकखादयस्य परन्तु अस्मिन् श्लोके एकं विशेषं वैशिष्ट्यम् अस्ति संस्कृतस्य
तृतीयविभक्तिः करणकारकः सूच्यते यत् लताः पत्राणि च उभयमपि खाद्यद्रव्यरूपेण उपयुज्यन्ते इति। अत्र अपि च अस्मिन् श्लोके प्राप्तसारे सयत्रके इति पदद्वयम् अत्यन्तं महत्त्वपूर्णम्। प्राप्तसारे इत्यनेन उचितसमये यदा भूमिः खाद्यस्य ग्रहणाय सज्जा भवति तदा एव खादः दातव्यः। सयत्रके इत्यनेन यत्नपूर्वकं सावधानेन च। अतः खादप्रयोगः केवलं खादस्य निक्षेपणं नास्ति, सः समयज्ञानेन यत्नेन भूमिज्ञानेन च करणीयः इति। यदा तु धान्यकणिकारशिः सस्याग्रपङ्क्तिषु क्षीरगर्भोदनः किश्चिदानतः दृश्यते क्रमादन्तः सारवती तत्सारस्तण्डुलोदयः। अत्र अस्मिन् भागे कश्यपः धान्यस्य परिपाकक्रमस्य 4 चरणान् वर्णयति। प्रथमः सस्यग्रप्पडिकः अर्थात् ग्रेन् हेड् एमर्जेन्स् इति। द्वितीयः क्षीरगर्भः धान्यस्य दुग्धावस्था। अयम् अत्यन्तं संवेदनशीलः कालः। अस्मिन् काले शुकाः, पक्षिणः, अकालवर्षः च एते सर्वे धान्यस्य नाशं कुर्वन्ति, अतः रक्षणम् अत्यावश्यकम्। तृतीयः सारवती पिण्डावस्था। चतुर्थः तण्डुलोदयः पूर्णपरिपाकः। कश्यपः अत्यन्तं सूक्ष्मदृष्ट्या धान्यस्य प्रत्येकम् अवस्थां वर्णयति। एतत् आधुनिक कृषिविज्ञानेनापि समर्थम् अस्ति इति अस्ति। अत्र पुनः अधिकं चर्चिता अस्ति अस्य विषय अधिकृत्य। अहम् अग्रे गच्छामि। अनुजीवकवर्गेश्च वृत्तेरत्यैस्तथा नराः एकदा वा प्रत्यहं वा मितः साह्यक्रियापरः। कश्यपः कटनकार्यस्य 3 पद्धतिः वर्णयति। एकदा सर्वम् एकस्मिन् दिने, प्रत्यहं प्रतिदिनं किञ्चित् किञ्चित्, मितः साह्यम् अर्थात् सर्वे कृषकाः मिलित्वा परस्परं साहाय्येन करोति। अस्मिन् तृतीयस्मिन् प्रकारे वैदिकलोककल्याणस्य भावः दृश्यते। एकः कृषकः अकेलः कार्यं न करोति, समुदायः मिलित्वा करोति। अद्यतनकाले अपि ग्रामेषु श्रमदानस्य परम्परा एतस्यैव प्राचीनपद्धत्याः जीवन्तः क्रमः अस्ति। श्लताग्राणानां सुपक्वानां दण्डानां व्रीहिसन्ततेः कलभूम्यां मर्दनेन धान्यानां कणिकावलिः वृषाणां महिपाषाणां च पादघट्टनकैस्तु वा।
इति श्लोकद्वयं स्तः। अस्मिन् भागे मर्दनप्रक्रियाः चत्वारः चरणाः वर्णिताः। प्रथमं शुष्यनं तुषाः स्वाभाविकतया शिथिलाः भवन्तु। द्वितीयं कलभूम्यां मर्दनं पतिता राजते रत्नगुम्बाविला। कलभूम्यां पतिताः कणिकाः रत्नमालावत् शोभन्ते। तृतीयं वृषभमहिषपादघटनं। परन्तु चतुर्थः चरणः अत्यन्तं महत्त्वपूर्णः। यदि धान्यं बीजार्थं स्थापनीयं तर्हि दिव्यत्यमर्दनं न करणीयम्, यतो हि तेन बीजस्य अंकुरशक्तिः नश्यति। एषः एकः अत्यन्तं परिष्कृतः वैज्ञानिकः अवलोकनः। आधुनिक बीजविज्ञानेन अपि अस्य समर्थनं क्रियते। अत्र मैन्युअल बीटिंग तथा एनिमल ट्रेडिंग इति द्वौ पद्धतौ आसीत्। अस्य अधिकृत्य अपि अत्र अहं प्रतिपादितमस्ति। अग्रे अवशिष्टं धान्यराशिं स्थापयेत् स्वानिकेतने। मृण्मयश्वापि भाण्डेषु दृढकाञ्चैर्निर्मितेषु मूषकादपि दृष्टा च एवं धान्यानां रक्षणं परम्। अस्मिन् भागे कश्यपः धान्यसङ्ग्रहणस्य विषये वदति। घटनानन्तरं मर्दनानन्तरं च धान्यं स्वनिकेतेन संरक्षितं स्थापनीयम्। परन्तु केवलं स्थापनं पर्याप्तं नास्ति, तत् यत्नपूर्वकं रक्षणीयमपि। कश्यपः विविधान् सङ्ग्रहण विकल्पान् वर्णयति। मृण्मयभाण्डानि, दृढकाञ्चनिर्मितपिटराणि, भूम्यां दृढस्थल्याम् अवटाः च। देशानुसारं परिस्थिति अनुसारं च उचितः विकल्पः अस्ति। अत्र विशेषपदं सोपानसंयुक्ते इति अस्ति, अर्थात् सोपनयुक्तम् अवटे। एतेन ज्ञायते यत् अवटाः केवलं गर्ताः नासन्, ते सुपरिकल्पिताः सोपनयुक्ताः सुलभप्रवेशाः च आसन्। धान्यरक्षणे त्रयः मुख्याः शत्रवः जलं, मूषकाः, तस्कराश्च। एतेभ्यः सर्वेभ्यः रक्षणं कर्तव्यम्। निम्बपत्राणि, भस्म च प्राकृतिककीटनाशकानि धान्येन सह स्थाप्यन्ते। एतत् सर्वं दृश्यते यत् कृषकस्य कर्तव्यं क्षेत्रे न समाप्यते। यावत् धान्यं गृहे सुरक्षितं न तिष्ठति तावत् पर्यन्तं कृषकधर्मः अपूर्णः इति। अत्र चित्राः अपि सन्ति।